दशकं 88 श्री सन्तानगोपालः फस्ट श्लोकं सान्द्रा सेकंड श्लोकं कल्यतां थर्ड श्लोकं मोक्षाब्दि 4-12 वरलु सान्द्रा प्रागेवाचार्यपुत्राहृतिनिशमनया स्वीयषट्सूनुवीक्षां प्रागेवाचार्यपुत्राहृतिनिशमनया स्वीयषट्सूनुवीक्षां काङ्क्षन्त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्यतेनार्चितस्त्वं काङ्क्षन्त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्यतेनार्चितस्त्वं धातुस्सापात् हिरण्यान्वितकशुभुभवान् शौरिजान् कंसभग्नान् धातुश्शापात् हिरण्यान्वितकशिपुभवान् शौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयताः पूर्वपुत्रान् मरीचेः आनीयैनान् प्रदर्श्य स्वपदमनयताः पूर्वपुत्रान् मरीचेः भ्रागेवाचार्यपुत्राहृतिनिशमनया स्वीयषट्सूनुवीक्षां काङ्क्षन्त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्यतेनार्चितस्त्वं धातुश्शापात् हिरण्यान्वितकशुभुभवान् शौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयताः पूर्वपुत्रान् मरीचेः श्रुतदेव इति श्रुतं द्विजेन्द्रं श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपत्वमनुगृहीतु कामो युगपत्वमनुगृहीतु कामो मिथिलां प्रापिततापसैः समेत मिथिलां प्रापिततापसैः समेतः श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपत्वमनुगृहीतु कामो मिथिलां प्रापिततापसैः समेतः गच्छन् त्रिमूर्तिरुभयोर्युगपन्निकेतं गच्छन् त्रिमूर्तिरुभयोर्युगपन्निकेतं एकेन भूरि विभवैर्विहितोपचारः एकेन भूरि विभवैर्विहितोपचारः अन्येन तद्धिनभृतैश्च फलौदनाद्यैः अन्येन तद्धिनभृतैश्च फलौदनाद्यैः तुल्यं प्रसेदित ददात च मुक्तिमाभ्यां तुल्यं प्रसेदित ददात च मुक्तिमाभ्यां गच्छन् विमूर्तिरुभयोर्युगपद्निकेतम् एकेन भूरि विभवैर्विहितोपचारः अन्येन तद्धिनभृतैश्च फलौदनाद्यैः तुल्यं प्रसेदित ददात च मुक्तिमाभ्याम् भूयो तद्भारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वं भूयो तद्भारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वं को वा दैवं निरुन्ध्यात् इति किल कथयन् विश्ववोढाप्यसोढाः को वा दैवं निरुन्ध्यात् इति किल कथयन् विश्ववोढाप्यसोढाः जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विधातुं परमतमपद प्रेक्षणो नेति मन्ये तत्त्वारूढां विधातुं परमतमपद प्रेक्षणेनेति मन्ये भूयो तद्वारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वं को वा दैवं निरुन्ध्यात् इति किल कथयन् विश्ववोढाप्यसोढाः जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विधातुं परमतमपद प्रेक्षणेनेति मन्ये नष्टा अष्टास्य पुत्राः पुनरपि तव तु उपेक्षया कष्टवादः नष्टाष्टास्य पुत्राः पुनरपि तव तु
उपेक्षया कष्टवादः स्पष्टो जातो जनानाम् अत तदवसरे द्वारकामापपार्थः स्पष्टो जातो जनानाम् अत तदवसरे द्वारकामापपार्थः मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्यप्ररोधं मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्यप्ररोधं श्रुत्वा चक्रे प्रतिज्ञाम् अनुपहृतसुतः सन्निवेश्ये कृशानुं श्रुत्वा चक्रे प्रतिज्ञाम् अनुपहृतसुतः सन्निवेक्ष्ये कृशानुं नष्टा अष्टास्य पुत्राः पुनरपि तव तु उपेक्षया कष्टवादः स्पष्टो जातो जनानाम् अत तदवसरे द्वारकामापपार्थः मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्यप्ररोधं श्रुत्वा चक्रे प्रतिज्ञाम् अनुपहृतसुतः सन्निवेक्ष्ये कृशानुम् मानीस त्वाम् अपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः मानीस त्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्दानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे रुन्दानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे यां यामैन्द्रीं तदान्याः सुरवरनगरीः विद्यया साध्यसत्यो यां यामैन्द्रीं तदान्याः सुरवरनगरीः विद्यया साध्यसत्यो मेघोद्योगः पतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत् मोघाद्योगः पतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत् मानीसत्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्दानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे यां यामैन्द्रीं तदान्याः सुरवरनगरीः विद्यया साध्यसत्यो मेघोद्योगः पतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत् सार्धं तेन प्रतीचीं दिशमति च विना चन्दनेनाभियातो सार्धं तेन प्रतीचीं दिशमति च विना चन्दनेनाभियातो लोकालोकं व्यतीतः तिमिरभरमतो चक्रधाम्ना निरुन्धन् लोकालोकं व्यतीतः तिमिरभरमतो चक्रधाम्ना निरुन्धन् चक्रां शुक्लिष्टदृष्टिं स्थितमतविजयं पश्य पश्येति वारां चक्रां शुक्लिष्टदृष्टिं स्थितमतविजयं पश्य पश्येति वारां पारे त्वं प्राददर्शः किमपि हि तमसां दूरदूरं पदं ते पारे त्वं प्राददर्शः किमपि हि तमसां दूरदूरं पदं ते सार्धं तेन प्रतीचीं दिशमति च विना चन्दनेनाभियातो लोकालोकं व्यतीतः तिमिरभरमतो चक्रधाम्ना निरुन्धन् चक्रां शुक्लिष्टदृष्टिं स्थितमतविजयं पश्य पश्येति वारां पारे त्वां प्राददर्शः किमपि हि तमसां दूरदूरं पदं ते तत्रासीनं भुजङ्गाधिपशयनतले दिव्यभूषायुधाद्यैः तत्रासीनं भुजङ्गाधिपशयनतले दिव्यभूषायुधाद्यैः आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गम् आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गं मूर्तीनाम् ईशितारं परमिह तिसृणाम् एकमर्थं श्रुतीनां मूर्तीनाम् ईशितारं परमिह तिसृणाम् एकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो नेमितक्षेमरूपं त्वामेव त्वं परात्मन्
प्रियसखसहितो नेमितक्षेमरूपं तत्रासीनं भुजङ्गादिपशयनतले दिव्यभूषायुधाद्यैः आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गं मूर्तीनाम् ईशितारं परमिह तिसृणाम् एकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो नेमितक्षेमरूपम् युवां मामेव त्वावधिकविवृत अन्तर्हिततया युवां मामेव त्वावधिकविवृत अन्तर्हिततया विभिन्नौ सन्द्रष्टुं स्वयमहमहर्षं द्विजसुतान् विभिन्नौ सन्द्रष्टुं स्वयमहमहर्षं द्विजसुतान् नयेतं द्रागेतानिति खलु विदीर्णान् पुनरमून् नायेतं द्रागेतानिति खलु विदीर्णान् पुनरमून् द्विजायातायाताः प्रणुतमहिमा पाण्डुजनुषा द्विजायादायादाः प्रणुतमहिमा पाण्डुजनुषा युवां मामेव द्वावधिकविवृत अन्तर्हिततया विभिन्नौ सन्द्रष्टुं स्वयमहमहर्षं द्विजसुतान् नयेतं द्रागेतानिति खलु वितीर्णान् पुनरमून् द्विजायादायादाः प्रणुतमहिमा पाण्डुजनुषा एवं नानाविहारैः जगदपि रमयन् वृष्णिवंशं प्रपुष्णन् एवं नानाविहारैः जगदपि रमयन् वृष्णिवंशं प्रपुष्णन् ईजानो यज्ञभेदैः अतुलविहृतिभिः प्रीणयन्नेण नेत्राः ईजानो यज्ञभेदैः अतुलविहृतिभिः प्रीणयन्नेण नेत्राः भूभारक्षेपदम्बात् पदकमलजुषां मोक्षणायावतीर्णः भूभारक्षेपदम्पात् पदकमलजुषां मोक्षणायावतीर्णः पूर्णं ब्रह्मैव साक्षात् यदुषु मनुदजता रूषितस्त्वं व्यलासी पूर्णं ब्रह्मैव साक्षात् यदुषु मनुजता रूषितस्त्वं व्यलासी एवं नानाविहारैः जगदभिरमयन् वृष्णिवंशं प्रपुष्णन् ईजानो यज्ञभेदैः अतुलविहृतिभिः प्रीणयन्नेण नेत्राः भूभारक्षेपदम्बात् पदकमलजुषां मोक्षणायावतीर्णः पूर्णं ब्रह्मैव साक्षात् यदुषु मनुजता रूषितस्त्वं व्यलासी प्रायेण द्वारवत्याम् अवृतदैतदा नारदस्त्वद्रसार्द्रः प्रायेण द्वारवत्याम् अवृतदैतदा नारदस्त्वद्रसार्द्रः तस्माल्लेभे कदाचित् खलु सुकृतनिधिः त्वत्पिता तत्त्वबोधं तस्माल्लेभे कदाचित् खलु सुकृतनिधिः त्वत्पिता तत्त्वबोधं भक्तानामग्रयायी स च खलु मतिमान् उद्धवस्त्वत्त एव भक्तानामग्रयायी स च खलु मतिमान् उद्धवस्त्वत्त एव प्राप्तो विज्ञानसारं स किल जनहितायाधुनास्ते पदर्यां प्राप्तो विज्ञानसारं स किल जनहितायाधुनास्ते पदर्याम् प्रायेण द्वारवत्याम् अवृतदैतदा नारदस्त्वद्रसार्द्रः तस्माल्लेभे कदाचित् खलु सुकृतनिधिः त्वत्पिता तत्त्वबोधं भक्तानामग्रयायी स च खलु मतिमान् उद्धवस्त्वत्त एव प्राप्तो विज्ञानसारं स किल जनहितायाधुनास्ते बदर्याम् सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग प्रभृतिभिः अतुलैः आश्रमैः योगभेदैः स्नेहद्वेषानुराग प्रभृतिभिरतुलैः
आश्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताम् अमृतपदमगुः सर्वतः सर्वलोकाः आर्तिं तीर्त्वा समस्ताम् अमृतपदमगुः सर्वतः सर्वलोकाः सत्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः सत्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग प्रभृतिविरतुलैः आश्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताम् अमृतपदमगुः सर्वतः सर्वलोकाः सत्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः श्रीहरये नमः।